क्षम्यताम् पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् वयं इदानीं गतदिवसे अस्माकं विषयः आसीत् किमस्ति पूर्वपद उत्तरपदयोः विशेषः इति अस्माभिः चर्चितः। अर्थात् समासः यदा भवति तर्हि पूर्वपदस्य कथं भवति, अनन्तरम् उत्तरपदस्य को वा विशेषः इत्यस्मिन् विषये अस्माभिः चर्चा कृता। इदानीं वयम् अग्रे गच्छामः। किञ्चित् समासभेदविस्तरः इति विषयः अस्ति। कारणं तत्र पूर्वं वयं पठितवन्तः, तत्र प्रति समासम् एकैकम् उदाहरणं वयं दृष्टवन्तः, एकैकं वा द्वयं वा एतत् पुस्तकानुसारम्। अहम् अन्यानि उदाहरणानि अपि दर्शितवान् इति भिन्नः विषयः, परन्तु अत्र चर्चितः एकैकम् उदाहरणम् इत्येव अस्ति। तर्हि किञ्चित् तत्र केचन नियमाः सन्ति एकैकस्मिन् समासे, तेन तत्र समासभेदविस्तरः इति कश्चन अपरं प्रकरणम् इदानीम् अद्य वयं कुर्मः। तत्र किमस्ति इत्युक्ते एकक्षणं स्क्रीन् शेर् करिष्यामि। तत्र अस्माकं ग्रन्थे यद् अस्माकं पठितुमस्ति तत्र तत्र चतुर्थं प्रकरणम् इति एकः विषयः अस्ति। चतुर्थं प्रकरणम् इत्यत्र भवन्तः जानन्ति, तत्र किञ्चित् आमुखरूपेण कथ्यते तत् समासभेदविस्तरः इति एतस्य नाम। तत्र एवमस्ति, सोदाहरणं समासभेदाः द्वितीयप्रकरणे निरूपिताः। अद् वयं दृष्टवन्तः। तृतीयप्रकरणं द्वितीयप्रकरणं समासभेद इति वयं दृष्टवन्तः। तृतीयं प्रकरणं वयं पूर्वोत्तरपदयोः विशेषः इति विषयेपि वयं चर्चितवन्तः, तदपि भवन्तः स्मरन्ति। तृतीयप्रकरणं। चतुर्थप्रकरणे किं भवति, एकैकस्य भेदस्य एकैकम् उदाहरणं प्रदर्शितं। कुत्र? द्वितीयप्रकरणे। द्वितीयप्रकरणे एकैकस्य एकैकम् उदाहरणं प्रदर्शितम्। उदाहरणाय षष्ठी तत्पुरुषः, राज्ञः पुरुषः, राजपुरुषः इति एकम् उदाहरणम् उक्त्वा वयम् अग्रे गतवन्तः। अत्र किमस्ति, तत्र आदर्शभूतानि तानि उदाहरणानि मनसि निधायैव बहुत्र समासं निश्चेतुं प्रभवामः। कारणं तत्र उक्तमस्ति, तदाधारेण शक्यते। तथापि समासे प्राधान्येन अंशद्वयं ज्ञातव्यं भवति। अर्थात् विषयद्वयं तत्र अस्माभिः ज्ञातव्यं भवति इति तत्र आचार्यः कथयति। तत्र किं किम् अस्ति, तदंशद्वयं किं किम् अस्ति समासे इत्युक्ते, तत्र एवमस्ति, समासः सर्वत्र भवति इति नास्ति। तदेव वदति, क्वचित् परिगणितैरेव शब्दैः समासः भवति। अर्थात् भवन्तः नियमान् वदन्ति, सर्वं वदन्ति, परन्तु सर्वत्र समासः भवति इति तु नास्ति। क्वचित् परिगणितैः शब्दैः समासः, परिगणितैरेव शब्दैः समासः भवति इति अस्ति। तत् कथमस्ति इत्युक्ते, उदाहरणाय पश्यतु, एकं तत्र किञ्चित् रहस्यं सः उद्घाटयति। यथा चोरात् भयम् इति अस्ति, तस्य पंचमी तत्पुरुषः चोरात् भयम् इति पंचमी तत्पुरुषः चोरभयम् इति भवति। चोरभयम् इति भवति चेत् अनन्तरं पश्यतु, एवमस्ति, वनं प्राप्तः, वनप्राप्तः इति भवति। एतत् सर्वं तत्र भवति। परन्तु तत्र पश्यतु, यदा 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 चोराद् भयं, चोरभयम्, अनन्तरं पुनः किमस्ति, वनं प्राप्तः इत्यत्र किमस्ति, वनप्राप्तः इत्यपि भवति। परन्तु चोराद् रक्षणम् इति अस्ति समासः। चोराद् रक्षणं, चोररक्षणम् इति समासः न भवति।
चोराद्रक्षणं चोररक्षणम् इति समासः न भवति। एवमेव पश्यतु, वनं प्राप्तवान्, वनं प्राप्तवान् इत्यत्र वनं प्राप्तवान् इति वा समासः किं भवति? उक्तार्थे न भवति, उक्तार्थे न भवति। अर्थात् चोरात् रक्षणम् इत्युक्ते कश्चन चोरः तस्मात् रक्षणं भवति इत्यर्थः। परन्तु चोररक्षणम् इति समासस्य अर्थः चोरस्य रक्षणम् इति भवति, चोरस्य रक्षणम् इति भवति, चोरात् रक्षणम् इत्यर्थः तत्र न भवति। एवमेव वनं प्राप्तवान् इत्युक्ते वनप्राप्तवान् इत्युक्ते सः अर्थः न भवति तत्र इति। तत्र समासे अपि सर्वत्र सर्वसमासः भवति इति न, कुत्रचित् एतद् दृष्ट्वा करणीयम् इति एकः विषयः अस्ति। तत्र एवमस्ति, पूर्वपदव्यवस्था इति अस्ति। एतत् पश्यतु, पूर्वपदव्यवस्था इति तत्र तद् द्वितीयः अंशः। अर्थात् प्रथमः अंशः एवमस्ति, क्वचित् परिगणितैरेव शब्दैः समासः भवति इति एकः नियमः, एकः अंशः। द्वितीयः अंशः, तत्र द्वितीयः अंशः पूर्वपदव्यवस्था इति अस्ति, पूर्वपदव्यवस्था इति अस्ति। तत्र एवं यदा पूर्वपदव्यवस्था इत्यत्र पश्यामः वयं, यथा तत्र पश्यतु, प्रथमः पुरुषः इति पुरुषः प्रथमः इति वा विग्रहे कृतेपि समासे प्रथमपुरुष इत्येव भवति, न तु पुरुषप्रथमः इति। अर्थात् तत्र पश्यतु, प्रथमः पुरुषः इति वा विग्रहं भवतु, पुरुषः प्रथमः इति वा विग्रहं भवतु, तत्र किं भवति? समासः कथं भवति? समासः निश्चयेन तत्र किं भवति? पुरुषप्रथमः इत्येव भवति। एवं तत्र अस्ति, अन्येपि सूक्ष्मांशाः तत्र ज्ञातव्याः भवन्ति। अतः द्वितीयप्रकरणे उक्तानाम् मुद्रणदोषः जातः, एकक्षणम्। उक्तानां भेदानामेव विस्तरेण निरूपणम् अत्र क्रियते इति उक्तं। तत्र निरूपणम् अत्र क्रियते इति इत्थं। तावतापि सर्वोऽपि समासविषयः उक्तः न भवति, प्रधानविषयाः केवलं निरूपिताः भवन्ति इति अस्ति तत्र। अर्थात् इत्युक्ते समासभेदविस्तरः तत्र अंशद्वयं भवति चर्चायाम्। एकं तु परिगणितैरेव शब्दैः समासः भवति, तर्हि केषां शब्दानां परिगणना अस्ति इति किञ्चित् ईषन्मात्रम् अत्र चर्चा भवति। द्वितीयं तु किमस्ति, पूर्वपद उत्तरपदव्यवस्था इत्यादि विषयेपि किञ्चित् चर्चा भवति। तर्हि एकैकं समासं स्वीकृत्य तत्र तेषां विषयाणाम् अत्र चर्चा क्रियते इति अत्रत्य चर्चायाः विषयः। वयम् अग्रे गच्छामः। इदानीं विषय अंशद्वयं भवद्भिः ज्ञातं स्यात् अत्र केषु विषयेषु चर्चा भवति इति। तत्पुरुषः इति चर्चायाः विषयः, तत्पुरुषसमासः अत्र चर्चायाः विषयः। तत्रापि प्रथमा तत्पुरुषः इति तत्र विषयः। प्रथमा तत्पुरुषः इति बहु दोषाः जाताः। प्रथमा तत्पुरुषः इति अत्र विषयः चर्चायाः। तत्र पश्यामः वयं पूर्व अपर अधर उत्तर शब्दाः समांशवाची अर्थशब्दश्च। अर्थशब्दाः भिन्न भिन्न अर्थे भवन्ति। तत्र समम् इति हाफ इत्यर्थे यः समांशवाची अर्थशब्दश्च किं भवति? तत्र अवयववाचकः सुबन्धेन सह समस्यन्ते इति अस्ति। सुबन्धेन सह समस्यन्ते, सुबन्धेन समस्यन्ते। अत्र मम अद्य रात्रौ किञ्चित् वेगेन एतत् कृतमिति कृत्वा किञ्चित् मुद्रणे कुत्रचित् दोषाः जाताः सन्ति, क्षम्यताम्। सुबन्धेन समस्यन्ते, किन्तु अवयवी एकत्वसंख्या विशिष्टः भवेत्
इति अस्ति एकत्वसंख्या विशिष्टो भवेत् इति नियमः अर्थात् तत्र किं किम् अस्ति अवयवी वाचकशब्देन सह अवयवी वाचक सुबन्धेन सह समस्यन्ते इति उक्तं तत्र तत्र एवमस्ति पश्यतु तत्र किं किम् अस्ति इति पूर्व अपर अधर उत्तरशब्दाः अनन्तरम् अर्धशब्दः एतेषां समासः कथं भवति अनन्तरं तत्र एवमस्ति यत्र एकं तु अत्र अवयव अवयवी सम्बन्धः दर्शयति यदा पूर्वं कायस्य इति शरीरस्य पूर्वभागः इत्यर्थः तत्र शरीरमिति अवयवी तस्य एकः भागः इति अवयवः पूर्णं शरीरम् अवयवी तस्य एकः भागः अवयवः इति पूर्वं कायस्य इति पूर्वकायः तत्र एकत्वसंख्या विशिष्टं भवति पूर्वं कायस्य इति पूर्वकायः तर्हि पूर्वशब्दस्य तत्र समासः द्वितीयम् उदाहरणं तत्र दत्तमस्ति अपरं गृहस्य इति अपरगृहम् इति भवति गृहस्य अपरः भागः इति तत्र अर्थः भवति तत्र एकं सूत्रमस्ति पूर्वापराधरोत्तरम् एकदेशिनैकाधिकरणे इति तत्र इदम् एकं सूत्रं तत्र एकक्षणं भवन्तः एकक्षणं तिष्ठ अहं दर्शयामि तत्र अष्टाध्यायी मध्ये अस्ति तत् सूत्रमस्ति एतत् पश्यतु अहम् एकक्षणं पूर्वापर इति भवतां केवलं दर्शयामि अहं तावदेव इदं सूत्रमस्ति पश्यतु पूर्वापराधरोत्तर क्षम्यताम् एकक्षणम् एतत् नास्ति एतत् सूत्रमस्ति पश्यतु पूर्वापराधरोत्तरम् एकदेशे एकाधिकरणे इति सूत्रमस्ति तत्र पश्यतु पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे एतेन सूत्रेण तत्र भवति पूर्वापराधर उत्तरम् एकदेशिना एकाधिकरणे इति तत्र सूत्रम् एतेन सूत्रेण अयं समासः भवति तत् समासविधायकसूत्रं केवलं भवतां ज्ञानाय दर्शितवान् कारणं तत्र तद् पुस्तकेपि तद् भवतां टिप्पणी मध्ये दत्तमस्ति एतत् एकं सूत्रं भवन्तः स्मरन्तु एतस्मिन् विषये इदानीं पूर्वोक्त इदानीं चर्चितविषये एतत् सूत्रम् अस्य नियमः अर्थात् एतस्य नियमः एतस्य उदाहरणः नियमः भवनस्य इति तत्र किमस्ति अधरं भवनस्य इति अधरभवनम् इति अस्ति अधरं भवनस्य तत्र किमस्ति अधरं भवनस्य इति अधरभवनम् इति अस्ति अर्धं पिप्पल्याः इति अर्धपिप्पली इति अस्ति उत्तरं रात्रेः इति उत्तररात्रः इति अस्ति एवं पूर्वोक्त उदाहरणानि तत्र दत्तानि एतैः शब्दैः सह समासः भवति इति नियमः तत्र पुनः अपरमस्ति सर्वोप्येकदेशवाचकः शब्दः कालवाचकेन शब्देन समस्यते इति उक्तं सर्वोपि एकदेशवाचकः शब्दः इत्युक्ते तत्र पूर्वं परं सायम् इत्यादिकम् अस्ति खलु एकदेशवाचकः तादृशशब्दाः कालवाचकेन यदा उदाहरणं मध्यम् अन्नः मध्याह्नः तत्र अन्नः इति कालवाचकशब्दः मध्यम् इति एकदेशवाचकः अर्थात् दिनस्य अन्नस्य एकः भागः एकदेशः मध्यम् अन्नः मध्याह्नः पूर्वम् अह्नः पूर्वाह्नः सायम् अह्नः तत्र केचन नागताः अन्यत् भवन्तः तत्र मध्यं रात्रेः मध्यरात्रेः इति अस्ति
अपरम् अन्नः अपराह्नः पश्चिमं रात्रेः पश्चिमरात्रः इत्यादि उदाहरणानि तत्र दत्तानि सन्ति। अत्र सर्वमस्ति। यदा सर्वोप्येकदेशवाचकः शब्दः कालवाचकेन शब्देन समस्यते इति नियमः तत्र। अत्र एकदेशवाचकस्य उदाहरणं तत्र मध्यम् इति एकदेशवाचकः शब्दः, अन्नः इति कालवाचकः शब्दः, तयोर्मध्ये समासः भवति मध्याह्नः। अपरं तु यदा पूर्वाह्नः मध्यरात्रम्, अन्य मध्यं रात्रेः इति मध्यरात्रं, पश्चिमं रात्रेः इति पश्चिमरात्रं पश्चिमरात्रः, एवमेवं भिन्न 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 मध्यरात्रः इति अस्ति, पुल्लिङ्गे अस्ति तदेकवारम्। एतद् इदानीं किञ्चित् वयं प्रथमतत्पुरुषस्य उक्त्वा द्वितीयतत्पुरुषः इति विषयः अस्ति। तत्रापि केचन शब्दाः निश्चिताः सन्ति, तैः सह एव समासः भवति। यदा उदाहरणाय तत्र द्वितीयाविभक्त्यन्तं सुबन्तं श्रित अतीत गत पतित गत अत्यस्त प्राप्त आपन्न पुनः गमि गमि इति शब्दः अस्ति। गमि आपन्न गमि गमि बुभुक्षु शब्दैः सह समस्यते इति उक्तमस्ति। गमि इति तत्र भवतां पुस्तकेपि तत्र कश्चन मुद्रा गमि इत्यपि अस्ति, गामि इत्यपि अस्ति। तत्र किञ्चित् गमि इति अस्ति, गामि इति अस्ति, द्वयमस्ति तत्र। यदा मिलित्वा लिखितं तत्र अत्र वस्तुतः इतोपि एकः दीर्घः अस्ति। पुस्तकेपि तथा किञ्चित् मुद्रणदोषः अस्ति। अन्यथा द्वयं द्वयं गमि गमि इति न भवति। गमि एकः शब्दः, गामि अपरः शब्दः, बुभुक्षु इति शब्दः। एतैः सह द्वितीयाविभक्त्यन्तं सुबन्तं समस्यते। द्वितीयाविभक्त्यन्तं सुबन्तं श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न इत्यादि तत्र तस्य कृतेपि एकं सूत्रमस्ति। किं सूत्रमस्ति इत्युक्ते तत्र द्वितीया श्रित अतीत गत अत्यस्त प्राप्त आपन्नैः इति तत्र सूत्रमस्ति। भवतां हस्ते यदि तद् समासप्रकरणम् इति पुस्तकमस्ति तर्हि तत्र द्रष्टुं शक्नोति। अत्र दर्शयामि अहम्। एतदस्ति सूत्रं द्वितीया, एतदस्ति इदं सूत्रं द्वितीया श्रित अतीत पतित गत अत्यस्त प्राप्तापन्नैः इति। द्वितीया श्रितातीत पतित गतात्यस्त प्राप्तापन्नैः इदं सूत्रमस्ति तस्य। अनन्तरं तस्मिन् विषये अपरम् एकमस्ति, गम्यादीनाम् उपसंख्यानम् इति एकं वार्तिकमपि अस्ति। गम्यादीनाम् उपसंख्यानम् इति एकं वार्तिकमपि अस्ति। एतद्विषयद्वयं तत्र अस्ति। तत्र पश्यतु, उदाहरणानि तत्र वयं द्रष्टुं शक्नुमः। किं किं कानि कानि उदाहरणानि सन्ति इति पश्यतु। यदा तत्र कृष्णं श्रितः, कृष्णश्रितः इति एकमस्ति। कृष्णं श्रितः, कृष्णश्रितः इति एकम् उदाहरणं। दुःखम् अतीतः, दुःखातीतः, दुःखम् अतीतः, दुःखातीतः। अनन्तरं कूपं पतितः, कूपपतितः। ग्रामं गतः, ग्रामं गतः इत्यत्र ग्रामं गतः इत्यत्र ग्रामगतः इति अस्ति। ग्रामं गतः, ग्रामगतः। तत्र ग्रामं गतः, ग्रामगतः इति तत्र एकमस्ति। तदि एवम्। अनन्तरं पुनः किं भवति? ग्रामं गतः, ग्रामगतः। मार्गम् अत्यस्तः, मार्गम् अत्यस्तः इत्यत्र मार्गात्यस्थः इति एकम् उदाहरणमस्ति। अनन्तरं शालां प्राप्तः,
शालां प्राप्तः इत्यत्र एवं भवति। शालां प्राप्तः इत्यत्र किं शाला प्राप्तः इति भवति समासः। तत्र एकैकस्य एकैकम् उदाहरणं तत्र दत्तमस्ति। शालां प्राप्तः, शाला प्राप्तः, संशयम् आपन्नः, एकैकस्य प्रयोगस्य एकैकम् उदाहरणं तत्र। संशयम् आपन्नः, संशयापन्नः, ग्रामं गमी इति अस्ति, ग्रामगमी, ग्रामं गमी, ग्रामगमी इति अस्ति। नगरं गामी, नगरगामी इति अस्ति। तदनन्तरं पुनः अन्नं बुभुक्षुः, अन्नबुभुक्षुः, भोक्तुम् इच्छु इति अर्थः, अन्नबुभुक्षुः इत्यर्थः। अत्र भवन्तः पश्यन्तु, एतस्य सर्वेषाम् एतेषां सर्वेषामपि शब्दानां तत्र पूर्वपदमस्ति, द्वितीया अस्ति। पूर्वपदं द्वितीया विभक्तौ अस्ति। कृष्णं, दुःखं, कूपं, ग्रामम्, अनन्तरं मार्गं, शालां, संशयं, ग्रामम् इति सर्वत्र पूर्वपदं तत्र द्वितीयान्तम् अस्ति। द्वितीया विभक्त्यन्तं सुबन्तम् अस्ति। तेन सह केषां शब्दानां भवति तत्र समासः इति निश्चितः अस्ति। श्रित, अतीत, पतित इत्यादि सर्वं तत्र दत्तमस्ति। तर्हि एतत् महत्वपूर्णं। तत्र पश्यतु, अत्यस्तप्राप्तापन्नगामि इति तत्सर्वं तत्र दत्तमस्ति। एतद् अस्माभिः तत्र ज्ञातव्यमस्ति। तत्र वयम् अग्रे इदानीम् एतं विषयं भवन्तः ज्ञातवन्तः इति मन्ये। अर्थात् द्वितीया विभक्त्यन्तं सुबन्तं पूर्वशब्दः भवति, उत्तरपदानि एतानि भवन्ति, अर्थात् श्रितातीत। अनन्तरं पूर्वपदं द्वितीया अस्ति इति कृत्वा, तदहं द्वितीयप्रकरणे सन्दर्भेपि उक्तवान्, पूर्वपदं द्वितीया विभक्त्यन्तम् अस्ति इति कृत्वा द्वितीया तत्पुरुषः इत्युच्यते। एतस्य नाम द्वितीया तत्पुरुषः इति एतेन कारणेन भवति। अत्र द्वितीयं पदं तत्र एषः एकः प्रश्नः। गमी इति गामी इति समानतः अर्थद्वयं, ग्रामं गमी इति ग्रामगमी इति, अनन्तरं नगरं गामी इति समानार्थः भवति तत्र। अग्रे गच्छामः वयम्। अनन्तरम् एतेषु उत्तरपदं श्रितातिषु दशसु अन्यतमं भवेत्, न अन्यत्। अत एव अन्नं भुक्तवान् इति अन्नभुक्तवान् इति रूपं न भवति। पश्यतु, तत्र एतेषु उत्तरपदं श्रितादिषु दशसु अन्यतमं भवेत्, अन्यान् शब्दान् न भवति। अत्र दश शब्दाः दत्ताः सन्ति। श्रित, अतीत, पतित, गत, अत्यस्त, प्राप्त, आपन्न, गमी, गामी, बुभुक्षु इति दश शब्दाः तत्र दत्ताः सन्ति। एतेषु कश्चन शब्दः भवति द्वितीया विभक्त्या सह भवति, तदा समासः भवति। अन्य शब्दाः न भवन्ति। अन्य शब्दानाम् एवं द्वितीया विभक्त्या सह भवति चेत् तत्र समासः भवति इति नास्ति। तत् ज्ञातव्यम् अस्माभिः। तस्मादेव यदा उदाहरणं पश्यामः, अन्नं भुक्तवान् इति उक्तम्, अन्नं भुक्तवान्, तर्हि तस्य समासः अन्नभुक्तवान् इति समासः न भवति। कारणं तत्र भुक्तवान् इति शब्दः एतेषु दशसु न अन्तर्भवति इति तत्र एवमस्ति। तस्मात् तत्र न भवति। इति द्वितीया तत्पुरुषः इति अस्ति। द्वितीया तत्पुरुषोत्तरं वयम् अग्रे गच्छामः। तृतीया तत्पुरुषः इति अस्ति। तत्र तृतीया तत्पुरुषस्य के नियमाः भवन्ति इति वयं पश्यामः। तत्रापि तृतीया प्रथमशब्दः तृतीयान्तशब्दः भवति। प्रथमशब्दः तृतीया विभक्त्यन्तं सुबन्तं। तत्र कैः शब्दैः सह समस्यते? पूर्व, सदृश, सम, ऊनार्थ, कलह, निपुण, मिश्र, सम्मिश्र, श्लक्ष्ण, अवर शब्दैः समस्यते। एवम् अस्ति तत्र। एतैः शब्दैः सह समस्यते इति अस्ति। पश्यतु किं किम् अस्ति, के शब्दाः? पूर्व, सदृश, सम, ऊनार्थ, कलह, निपुण, मिश्र, निपुण, अनन्तरं मिश्र इति अस्ति। तत्र भिन्न भिन्न शब्दाः भवन्ति। तत्र निपुण अनन्तरं मिश्र इति अस्ति। तत्र भिन्न भिन्न शब्दाः तत्र सन्ति।
तदनन्तरं पुनः मिश्रशब्दानन्तरं सम्मिश्रशब्दः पुनः किमस्ति सम्मिश्रशब्दानन्तरं तत्र श्लक्ष्ण इति शब्दः अवरशब्दः इत्यादि शब्दैः सह समस्यते इति अस्ति। पूर्व सदृश सम ऊनार्थ कलह निपुण मिश्र श्लक्षणैः इति तत्र सूत्रमस्ति अस्मिन् विषये। यदा सिद्धान्तकौमुद्याम् इदं सूत्रं तस्य प्रमाणं किमस्ति पूर्व सदृश सम ऊनार्थ कलह निपुण मिश्र श्लक्षणैः इति सूत्रं पुस्तके दत्तमस्ति। भवन्तः यदा सूत्रसङ्ख्यां स्मरन्तु तत्र एकवारं 2131 एकवारं दर्शयामि। सूत्रमस्ति पूर्वसदृश एतत् पश्यतु। इदं सूत्रं पूर्व सदृश सम ऊनार्थ कलह निपुण मिश्र श्लक्षणैः पूर्व सदृश समोनार्थ कलह निपुण मिश्र श्लक्षणैः इदं सूत्रमस्ति। तेन सूत्रेण अयं नियमः भवति। तत्र पश्यतु एकैकस्य उदाहरणं वयं पश्यामः। तत्र एवमस्ति। प्रथमं तत्र अस्ति मासेन पूर्वः इति मासपूर्वः इति उदाहरणं। तत्र पूर्वशब्दः पूर्वपदं तृतीया विभक्त्यन्तमस्ति, उत्तरपदं पूर्वशब्दः अस्ति। पूर्वपदं तृतीया विभक्त्यन्तशब्दः, उत्तरपदं पूर्वशब्दः। एतद् अस्माभिः तत्र अवलोकनीयम्। तद् महत्त्वपूर्णमस्ति। अर्थात् पूर्वपदस्य विभक्ति इति महत्त्वपूर्णमस्ति। उत्तरपदं पूर्वोक्तशब्देषु कश्चन एकः शब्दः भवति इति तत्र नियमः। पश्यतु, सदृशशब्दः मात्रासदृशः। मात्राशब्दः मात्राशब्देन सह तत्र किं भवति मातृसदृशः इति भवति। मात्रासदृशः मातृसदृशः। पित्रासमः पित्रासमः समः इति शब्दः। पित्रा इति तृतीया, पित्रासमः पितृसमः। माशेन ऊनम् ऊनार्थकशब्दाः। तत्र कश्चन नियमः पूर्वमेव सूचितः। ऊनार्थः इत्युक्ते ऊनार्थबोधकानि पर्यायपदानि। तत्र ऊन इति शब्देनैव भवितव्यम् इति नियमः नास्ति। ऊन इत्यर्थे ये शब्दाः भवन्ति ते सर्वे शब्दाः तत्र भवन्ति। अत्र ऊन इति पर्टिक्युलर् स एव शब्दः भवेत् इति नास्ति। तत् पर्यायशब्दाः अपि भवितुम् अर्हन्ति। माशेन ऊनम्। ऊनम् इत्युक्ते नूनम् इत्यर्थः। माशेन ऊनं माशोनम् इति तत्र पश्यतु। अग्रिमम् उदाहरणं माशेन किं भवति। माशेन किम् उदाहरणं दत्तमस्ति। माशेन विकलं। विकलम् इति नूनम् इत्यर्थे। माशेन विकलं माशविकलम् इति अस्ति। माशेन विकलं माशविकलम् इति एकम् उदाहरणं दत्तमस्ति। मासेन अवरः अवरशब्दः। मासेन अवरः मासावरः। मासेन पूर्वः आचारेण निपुणः आचारनिपुणः। गुडेन मिश्रः गुडमिश्रः। गुडेन सम्मिश्रः गुडसम्मिश्रः। वाचाकलहः वाक्कलहः। एवम् एतावन्तः शब्दाः दत्ताः सन्ति। तत्र पूर्वोक्तशब्दानाम् उदाहरणानि एतानि सन्ति। तत्र एते पूर्वोक्तशब्दाः। तत्र इतोपि कश्चन नियमः अस्ति तृतीया तत्पुरुषे। तत्र नियमद्वयमस्ति। एतत्तु एतैः शब्दैः सह समासः भवति इति उक्तं। पूर्वं तृतीया विभक्त्यन्तशब्दः भवति, उत्तरशब्दाः एते भवन्ति, तेभ्यः तत्र समासः भवति। इतोपि तत्र
पश्यतु कश्चन अपरः नियमः अस्ति तृतीया विभक्त्यन्तं कृदन्तेन प्रायः समस्यते कृदन्त शब्दान् वयं जानीमः कृदन्त शब्दैः सह समस्यते तत्र एवमस्ति तत्र तृतीया विभक्त्यन्तम् अर्थात् कर्तृतृतीयान्तम् अनन्तरं करणतृतीयान्तं वा भवेत् कारणं तत्र तृतीया विभक्त्यन्तम् उभयदा भवति तत्र तृतीया विभक्त्यन्तम् इत्युक्ते तत्र कर्तृकरणयो तृतीया इति नियमः वयं यथा वयं जानीमः विभक्ति प्रकरणे वयं पठितवन्तः तत्र किम् अस्ति कारक प्रकरणे वयं पठितवन्तः कर्तृकरणयोस्तृतीया क्षम्यतां कर्तृकरणे कृता बहुलम् इत्यत्र अस्ति अनन्तरं कर्तृकरणयोस्तृतीया इत्यपि अस्ति तत्र उभयमपि अस्माभिः स्मर्तव्यं भवति कारणं तृतीया कर्तृतृतीया अपि भवति करणतृतीया अपि भवति तृतीया विभक्ति कर्तृर्थे अपि भवति करणार्थे अपि भवति तर्हि अत्र तृतीया विभक्त्यन्तं कथं भवति इति पश्यतु यदा उदाहरणाय तत्र पश्यतु हरिणा त्रातः इति अस्ति एकं विग्रहवाक्यं हरिणा त्रातः हरिणा त्रातः इत्यत्र हरित्रातः इति समासः हरित्रातः तत्र हरिणा इति कर्तृतृतीया अस्ति तत्र हरिणा इति कर्तृर्थे तृतीया अस्ति द्वितीयम् उदाहरणं पश्यतु नखैः भिन्नः नखैः भिन्नः इत्यत्र नखैः इति करणमस्ति भेत्तुं करणमस्ति नखं तस्मात् करणतृतीया इति तत्र अस्ति नखैः इति तत्र तृतीया अस्ति परन्तु करणकारकम् अस्ति तर्हि हरिणा इति कर्तृकारकं तृतीया विभक्ति नखैः इति करणतृतीयान्तम् इति अस्ति उभयोरपि विषयः अत्र अन्तर्भूतः अस्ति तृतीया विभक्त्यन्तं कृदन्तेन प्रायः समस्यते इत्यत्र कर्तृतृतीया अपि अन्तर्भूता भवति करणतृतीया अपि अन्तर्भूता भवति इति तस्य अर्थः उभयमपि तत्र भवति यथा पश्यतु हरिणा त्रातः हरित्रातः त्रातः इति कृदन्तशब्दः त्रातः इति कृदन्तशब्दः हरिणा त्रातः त्रातः इति कृदन्तशब्दः अनन्तरं नखैः भिन्नः इत्यत्र नखभिन्नः इति समासः भवति नखसमासः भवति तत्रापि भिन्नः इति भिजधातोः कृदन्तशब्दः कृत्प्रत्ययान्तः शब्दः भिन्नः तेन कृतम् इत्यत्र तत्कृतम् इति भवति कृतम् इति कृदन्तशब्दः कालिदासेन रचितम् इत्यत्र कालिदासरचितम् इति भवति कालिदासेन रचितं कालिदासरचितं रचितम् इति कृदन्तप्रयोगः कालिदासेन इति कर्तृतृतीया इति एवं भवति परशुना विच्छिन्नः इत्यत्र किं भवति परशुना विच्छिन्नः इत्यत्र परशुना इति तृतीया विच्छिन्नः इति कृदन्तशब्दः तत्रापि एवमेव नियमः भवति तत्र तदुक्तं यदा खड्गेन छिन्नः तत्रापि मुद्रणदोषः खड्गच्छिन्नः तत्र वयं पश्यामः अपरमपि इतोपि एकः विषयः तत्र अस्ति संस्कारद्रव्यम् एक लघुविषयः अस्ति तत्र इतः पूर्वमपि प्रायः इति अस्ति प्रयोगे अर्थात् वयम् आरम्भे दृष्टवन्तः तृतीया विभक्त्यन्तं कृदन्तेन प्रायः समस्यते इति प्रयोगः कृतः भवन्तः पश्यन्तु तदा भवतां पुस्तके प्रायः इति कथनात् यदा उदाहरणाय दण्डेन ताडितवान् इत्यत्र ताडितवान् इति कृदन्तप्रयोगः ताडितवान् इति कृत्प्रयोगः अस्ति खलु ताडितवान् इति शब्दः तव तु प्रत्ययान्तः कृदन्तशब्दः परन्तु तत्र समासः न भवति दण्डेन ताडितवान् दण्डताडितवान् इति समासः न भवति
पूर्वोक्त नियमः प्रायः इत्यस्य आशयः एषः। इत्युक्ते तत्र तवतु प्रत्ययेन सह समासः न भवति, तदेव प्रायः इति कथनं। दण्डेन ताडितवान् दण्डताडितवान् इति समासः न भवति इत्यर्थः। अपरमस्ति संस्कारद्रव्यं दध्यादि अन्नवाचिनः मिश्रीकरणं गुडादि च भक्ष्यवाचिना समस्यते। अन्नवाचिना भक्ष्यवाचिना च समस्यते। संस्कारद्रव्यं भवति। यदा उदाहरणाय दधि ओदने दधि स्थापयति मिश्रीकरोति तर्हि तद् दध्ना ओदनः दध्योदनः। यदा तत्र किमस्ति ओदनादि अन्नवाची दध्यादि अन्नवाची अस्ति, तत्र किमपि अन्यद् योजयति, तत्र मिश्रीकरणं करोति तर्हि तत्र किं भवति, तत्र मिश्रीकरणं भवति, तत्र समासः भवति। दध्ना ओदनः, तत्र संस्कारद्रव्यमस्ति दधि, ओदनं तु अस्ति एव, तर्हि तत्र मिश्रीकरोति। कारणम् ओदनम् इति तत्र ओदनस्य विकारः नास्ति खलु, ओदनमिति ओदनः इति निर्विकारः, तत्र संस्कारः क्रियते दधि स्थापयित्वा, तर्हि तत्र भिन्नरुचिः भवति। तर्हि दध्ना ओदनः दध्योदनः। यदा पृथुके गुडं स्थापयति, गुडेन पृथुकाः गुडेन पृथुकाः गुडेन पृथुकाः गुडपृथुकाः इति भवन्ति। एवं भवति गुडपृथुकाः। क्षीरेण ओदनः क्षीरोदनः, क्षीरेण ओदनः क्षीरोदनः। गुडेन धानाः गुडधानाः इति भवति। गुडेन धानाः किं भवति तत्र भ्रष्टयवाः इति सन्ति। तत्र भ्रष्टयवाः इत्युक्ते यदा भर्जनं करोति खलु, यदा किञ्चित् एवं यदा वयं जानीमः, धानाः गुडेन धानाः इत्युक्ते भ्रष्टयवाः। यवाः इति यदा किं यवाः इत्युक्ते धान्यविशेषः, यव इति कोण् इत्यादिकं वदति खलु, तस्य यवः तस्य धानाः इति वदन्ति। धानाः इत्युक्ते भ्रष्टयवाः इति तस्य अर्थः दत्तः अस्ति तत्र धानाः इति शब्दस्य। एवं तस्य विवरणमस्ति। अनन्तरं तत्र अग्रे गच्छामः वयम्। इति इदानीं विषयत्रयम् अत्र चर्चितम् अस्माभिः। केचन शब्दाः पूर्वं सूचिताः तृतीयान्तशब्देन सह, तृतीयाविभक्त्यन्तं कृदन्तेन सह समस्यते इत्यपि उक्तं। तदनन्तरं संस्कारद्रव्यम् इति विषयः अपि आगतः। एवं त्रिधा तत्र तृतीया तत्पुरुषस्य विषयः अस्ति। तत्र एतस्य कृतेपि सूत्राणि अपि सन्ति। कर्तृकरणे कृता बहुलम् इति एकं सूत्रं। द्वितीयं सूत्रं द्वितीयनियमस्य अन्नेन व्यञ्जनम् इति अस्ति। अन्नेन व्यञ्जनम् इति संस्कारद्रव्यविषये। संस्कारद्रव्यविषयम् इति उक्तं खलु, दध्यादि अन्नवाचिना, तस्य सूत्रमस्ति अन्नेन व्यञ्जनम् इति एकं सूत्रं, भक्ष्येण मिश्रीकरणम् इति अपरं सूत्रम्। भक्ष्येण मिश्रीकरणम् इति अपरं सूत्रम् इति तत्र नियमः अस्ति तस्य। एवं तावत्पर्यन्तं तत्र तस्य नियमः। इदानीं तृतीया तत्पुरुषः इति तस्य एते नियमाः। तदनन्तरं पुनः वयम् अग्रे गच्छामः। तत्र एतदस्ति चतुर्थी तत्पुरुषः। चतुर्थी तत्पुरुषे कश्चन नियमाः सन्ति, तस्मिन् विषये इदानीम् उच्यते। तत्र चतुर्थी तत्पुरुषस्य कथनात् पूर्वम् एकनिमेषः, एकक्षणम्।
चतुर्थी तत्पुरुषः इत्यत्र पश्यतु केचन विषयाः तत्र चर्चनीयाः सन्ति। किं किमस्ति इति पश्यामः। चतुर्थी विभक्त्यन्तं कैः शब्दैः तदर्थ अर्थ बलि हित सुख रक्षित शब्दैः समस्यते इति उक्तं। तत्रापि एवमस्ति। पूर्वपदं चतुर्थ्यन्तं स्यात्, उत्तरपदं किं किं तदर्थ अर्थ बलि हित सुख रक्षित शब्दैः समस्यते इति उक्तम्। तत्र पश्यतु, तदर्थः, तत्र प्रथमः शब्दः अस्ति तदर्थः इति शब्दः अस्ति। तदर्थः इत्युक्ते किमस्ति इत्युक्ते तस्य विवरणं करोति। चतुर्थ्यन्तवाच्याय यत् तत् इति उक्तं। तत्र वाच्यं वाचकम् इति भवन्तः जानन्ति। वाचकम् इत्युक्ते शब्दः, वाच्यम् इत्युक्ते तस्य अर्थः। तर्हि चतुर्थ्यन्त शब्दस्य वाच्यम् इत्युक्ते तस्य अर्थः। तस्य कृते यद् भवति तत् तदर्थ इति। यदा उदाहरणाय तत्र एवम् अस्ति, प्रकृति विवृति भावे एव अयं तादर्थेन समासः इति। यदा उदाहरणाय अहं स्पष्टं करिष्यामि। कुण्डलाय हिरण्यम् इति विग्रहवाक्यम् अस्ति। कुण्डलाय हिरण्यम्, हिरण्यम् इति सुवर्णम् इत्यर्थः। तत्र पश्यतु, चतुर्थ्यन्त शब्दः अस्ति कुण्डल शब्दः। कुण्डलाय, कुण्डलमिति आभूषणं, कुण्डलमिति एक प्रकारक आभूषणम् अस्ति। तर्हि कुण्डलाय इति चतुर्थ्यन्त शब्दः, तस्य वाच्यम् इति कुण्डलमिति वस्तुविशेषः। तर्हि तस्मै वस्तुविशेषाय सुवर्णम् इत्यर्थः। तदर्थं कुण्डलनिर्माणार्थं हिरण्यम् इत्यर्थः भवति तस्य। कुण्डलाय हिरण्यम् इति प्रकृतिविकृतिभावः। पूर्वं सुवर्णमस्ति प्रकृति, तस्य विकृति अस्ति कुण्डलम्। अर्थात् मूलरूपं सुवर्णमस्ति, तस्य परिवर्तनमस्ति किं विकृति। तस्मादेव प्रकृतिविकृतिभावः अत्र इष्यते इति अस्ति। तत्र प्रकृति पश्यतु, अत्र चतुर्थ्यन्तवाच्यं कुण्डलं, तस्मै कुण्डलाय यत् तत् हिरण्यम्। अत्र हिरण्यं प्रकृति, कुण्डलं विकृति। प्रकृति विकृति भावः भवति खलु तत्र। यदा अपरमस्ति, यदा यदा अस्ति दुग्धं, दुग्धं प्रकृति, दधि विकृति अस्ति। दुग्धं प्रकृति अस्ति, दधि विकृति अस्ति। तदेव प्रकृति विकृति भावः इत्युच्यते। अग्रे गच्छामः। तत्र पश्यतु, तर्हि प्रथम उदाहरणं स्पष्टं, तदर्थ इत्यस्य उदाहरणं स्पष्टं। तत्र कुण्डलाय हिरण्यम् इति अस्ति। यदा सिद्धान्तकौमुदी ग्रन्थे अपरम् एकम् उदाहरणमपि दत्तमस्ति, तद् अग्रे अग्रे चर्चायां दर्शयति। अस्तु, अर्थशब्दः इत्युक्ते किं भवति? अर्थशब्देन चतुर्थ्यन्तं नित्यं समस्यते। यदा तत्र कथमस्ति इत्युक्ते विशेषस्य यल्लिङ्गं तल्लिङ्गं च भवति। नित्यसमासत्वात् विग्रहवाक्ये अर्थशब्दस्य श्रवणं न भवति। कारणं तत्र नित्यसमासः अस्ति खलु। नित्यसमासे विग्रहवाक्ये सर्वे शब्दाः भवेयुः इति न वयं जानीमः। कारणं पूर्वमपि अस्माभिः अस्मिन् विषये चर्चितमस्ति। ये नित्यसमासाः भवन्ति तत्र सर्वे शब्दाः विग्रहवाक्ये न भवन्ति, एवमस्ति। तर्हि नित्यसमासत्वात् विग्रहवाक्ये अर्थशब्दस्य श्रवणं न भवति। तस्मात् तत्र एवं भवति। पश्यतु, द्विजाय अयं, द्विजार्थः सूपः, द्विजस्य कृते निर्मितः सूपः, द्विजाय अयम् इति द्विजार्थः इति भवति। तत्र विग्रहवाक्ये अर्थशब्दः न श्रूयते, विग्रहवाक्ये अर्थशब्दः नास्ति, द्विजाय अयम् इत्येव अस्ति। परन्तु समासः किं भवति? द्विजार्थः इति भवति। अनन्तरं तत्र विशेष्यं यद् भवति तस्य लिङ्गं भवति समासस्य।
यदा यदा विशेष्यम् इत्युक्ते तत्र सूपः इति विशेष्यं, सूपः इति पुल्लिङ्गशब्दः, तस्मात् द्विजार्थः सूपः इति भवति। यदा यदा एवं भवति, यदा यवागु इति भवति स्त्रीलिङ्गशब्दः, द्विजार्था यवागु इति भवति। दुग्धम् इति चिन्तयतु, दुग्धम् इति चिन्तयतु विशेष्यं, तर्हि द्विजार्थं दुग्धम् इति भवति। यद्विशेषणं भवति तस्य आधारेण तस्य लिङ्गनिर्णयः भवति। यदा अत्र सूपः इति पुल्लिङ्गे अस्ति, सूपः इति पुल्लिङ्गे अस्ति, तस्मात् समस्तशब्दस्यापि लिङ्गं पुल्लिङ्गम् अस्ति, द्विजार्थः इति, द्विजार्थः सूपः। पश्यतु, अग्रे वयं कानिचन उदाहरणानि पश्यामः एतस्य। तत्र यदा यदा कुण्डलाय हिरण्यं, तत्रापि कुण्डलाय हिरण्यं कुण्डलहिरण्यम् इति अस्ति, द्विजाय अयं द्विजार्थः सूपः अस्ति, छात्राय इयं छात्रार्थाय वागुः इति अस्ति स्त्रीलिङ्गशब्दः, शिशवे इदं शिश्वर्थं पयः इति नपुंसकलिङ्गस्य उदाहरणमस्ति। यद् सर्वं तत्र उक्तं, तत्र इतोपि द्वित्रि उदाहरणानि सन्ति, तत्र मुद्रणेन आगतानि सन्ति। यदा यूपाय दारु, यूपदारु इति अस्ति, यूपाय दारु यूपदारु इति एकम् उदाहरणमस्ति, तदर्थता। भूतेभ्यो बलिः, भूतेभ्यो बलिः भूतबलि, भूतेभ्यो बलिः इत्यत्र भूतबलि इति अस्ति, तत्र बलिशब्दस्य उदाहरणं, तदर्थार्थबलि, तदर्थार्थबलिहित सुखरक्षितैः इति। तदनन्तरं कुण्डलाय हिरण्यम् अत्र दत्तमस्ति। महोदय, एकः प्रश्नः अस्ति, यूपदारु इति नपुंसकलिङ्गम् अस्ति वा? एवम् एवम् एवं, यूपदारु इति नपुंसक, दारु शब्दः नपुंसकलिङ्गशब्दः, काष्ठम् इत्यर्थः। काष्ठमित्यर्थे यूप दारु शब्दस्य प्रयोगः। यूप इत्युक्ते यज्ञस्तम्भः, यूप इत्युक्ते यज्ञस्तम्भः, यज्ञः यत्र प्रवर्तते तत्र कश्चन स्तम्भः प्रतिष्ठते, तस्य नाम अस्ति यूपः इति। यूपे तत्र यदा पश्वादीनां बन्धनम् इत्यादिकं तत्र कुर्वन्ति, तदर्थं यत् काष्ठमस्ति तद् यूपदारु, अर्थात् यूपनिर्माणाय यद्दारु तत् यूपदारु इति। यदा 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 कुण्डलाय हिरण्यम् इव, यदा कुण्डलाय हिरण्यम् इव। धन्यवादः। अर्थादीन् पञ्चशब्दान् विहाय चतुर्थ्यन्तम् अन्येन केनापि पदेन न समस्यते। अर्थात् किं किम्? अर्थ, बलि, हित, सुख, रक्षित इति एते शब्दाः पञ्चशब्दाः। के किं किं भवति? अर्थ, बलि, अनन्तरं हित, अनन्तरं सुख, रक्षित इति पञ्चशब्दाः। तान् शब्दान् विहाय चतुर्थ्यन्तशब्दस्य अन्येन केनापि पदेन सह न समस्यते। प्रकृति विकृति भावे तु तदर्थसमासः भवति, तथा भिन्नः विषयः। तादृशानि विरलानि एव उदाहरणानि भवन्ति। अतः पश्यतु, गुरुदक्षिणा इत्यादौ गुरवे दक्षिणा इति न विग्रहः। गुरुदक्षिणा इत्यत्र वयं श्रुत्वा एवं भवति, गुरवे दक्षिणा इति विग्रहवाक्यं कर्तुं मनः भवति, परन्तु तथा नास्ति। गुरवे दक्षिणा न भवति, गुरोः दक्षिणा इति तत्र तस्य विग्रहवाक्यं भवति। गुरुदक्षिणा इत्यस्य गुरुदक्षिणा इति तदेव तत्र गुरुः, गुरुदक्षिणा इत्यत्र गुरवे दक्षिणा इति न विग्रहः भवति तत्र, किन्तु गुरोः दक्षिणा इत्येव तत्र विग्रहः भवति इति अस्ति, इत्येव विग्रहः। अग्रे पंचमी तत्पुरुषः। पंचमी तत्पुरुषे कथं भवति इति पश्यामः वयं। तत्र भय, भीत, भीति, भी एतैः शब्दैः सह तत्र समासः भवति। किं किं? पंचमी विभक्त्यन्तं भय, भीत, भीति,
भी शब्दैः सह समस्यते। तत्र पंचमी भयेन इति सूत्रमस्ति। पंचमी भयेन तत्र एवं नियमः। पंचमी भयेन तत्र पश्यतु, अयं विषयः बहु सरलः। चोरात् भयं, चोरभयं तदेकम् उदाहरणम्। अपरम् उदाहरणं वृकात्, वृकः इति मृगविशेषः, जन्तुविशेषः। वृकात् भीतिः, वृकभीतिः। व्याघ्रात् भीतः, व्याघ्रभीतः। वृश्चिकात् भीः, वृश्चिकभीः। एतेष्वपि उत्तरपदं भयादिषु अन्यतमं भवेत्, न अन्यत्। तत्र एव नियमः। अर्थात् उत्तरपदं भय, भीत, भीति, भी इति चतुर्षु शब्देषु एकः शब्दः भवति, अन्यत् न भवति। तस्मात् किं भवति तत्र पश्यतु, चोराद् रक्षितः, चोराद् रक्षितः, चोररक्षितः। व्याघ्रात् त्रातः, व्याघ्रत्रातः इति समासः न भवति। तत्र तथा समासः न भवति। व्याघ्रात् त्रातः इति व्याघ्रत्रातः इति, चोराद् रक्षितः इति चोर अन्य शब्दाः न भवन्ति। रक्षितः वा त्रातः वा तादृशशब्दाः न। अस्तु महोदय, यदा चोरात् रक्षितः इति अस्ति, रक्षित तो चतुर्थी तत्पुरुषे आगच्छति। सो चोरे रक्षितः, चोरात् रक्षितः। चोराद् रक्षितमिति पंचमी भवति। किन्तु रक्षित शब्द चतुर्थी तत्पुरुषे आगच्छति वा? रक्षित सत्यं सत्यं। सो चोराय, सो चतुर्थी तत्र समासः न भवति। तत्र सः अर्थः न भवति खलु। चोराय रक्षित इति कथं भवति? चोराय किं रक्षणं भवति? अर्थः अपि भवेत् न। चोराद् रक्षितः, चोराद् रक्षितः इत्येव भवति। चोररक्षितः इति समासः तत्र न भवति। अस्तु, स एव अस्माकं विषयः न। सर्वत्र समासः न भवति इति विषयः। अस्माकं चर्चायाः विषयः एव सः। सर्वत्र समासः न भवति। यदा केवलं द्वौ शब्दौ तत्र भवतः तत्र किं भवति, तत्र सामर्थ्यमपि अस्ति, तथापि समासः न भवति। यदा चोरात् रक्षणम् इत्यत्र सामर्थ्यमस्ति, समासं भवितुं सामर्थ्यमस्ति, परन्तु समासः न भवति। समासः भवति चेत् तत्र कन्फ्यूषन् भवति। तत्र चोराद् रक्षितः इति चोररक्षितः, चोररक्षितः इत्युक्ते चोराद् रक्षितः वा चोराय रक्षितः वा इति कन्फ्यूषन् भवति। तत्र समासः न भवति। व्याघ्रात् त्रातः, व्याघ्रत्रातः। यदा व्याघ्रत्रातः, व्याघ्रात् त्रातः वा व्याघ्रेण त्रातः वा व्याघ्राय त्रातः वा इति तत्र अर्थः सम्यक् न भवति। व्याघ्रात् त्रातः इत्यत्र व्याघ्रत्रातः इति तत्र समासः न भवति इति उक्तं। तत्र षष्ठी तत्पुरुषः। तत्र इतोपि किञ्चित् विवरणमस्ति एतस्मिन् प्रकरणे। ग्रामात् निर्गतः, एकक्षणम्, इतोपि किञ्चिदस्ति। ग्रामात् निर्गतः, ग्रामनिर्गतः। अधर्मात् जुगुप्सुः, अधर्मजुगुप्सुः इति समासः भवति इति भाष्यकारः। अर्थात् भाष्ये किञ्चित् विशिष्टः नियमः कृतः अस्ति द्वयोः शब्दयोः विषये। वस्तुतः सिद्धान्तकौमुदी सूत्रानुसारम्, अष्टाध्यायी सूत्रानुसारम् एतद् भवितुं नार्हति। ग्रामात् निर्गतः, ग्रामनिर्गतः। अधर्मात् जुगुप्सुः, अधर्मजुगुप्सुः इति समासः भवति इति भाष्यकारस्य मतमस्ति। तदेक विशिष्टनियमः तत्र दत्तः अस्ति। कतिपयान्येव पञ्चम्यन्तानि, कतिपयान्येव पञ्चम्यन्तानि अपेत, अपोठ, मुक्त, पतित, अपत्रस्थ शब्दैः समस्यन्ते इति उक्तम्। तत्र केचन इतोपि शब्दाः पञ्चम्यन्तानि, कैः सह? अपेतः, अपोठः, मुक्तः, पतितः,
अपत्रस्तः इत्यादि शब्दैः तत्र समस्यते इति कश्चन विशेषनियमः अस्ति। तत्र सुखात् अपेतः, सुखात् अपेतः, सुखोपेतः, सुखापेतः, तत्रापि किञ्चित् मुद्रणं अपेतः इत्येव अस्ति। तत्र अपेतः सुखापेतः कल्पनायाः अपोठः, कल्पनायाः उपरि इत्यर्थः। तत्र कल्पनापोठः। अनन्तरं चक्राद् मुक्तः, चक्रमुक्तः इति एकम् उदाहरणं। तरंगात् अपत्रस्थः रक्षितः, स्वर्गात् पतितः स्वर्गपतितः, तरंगात् अपत्रस्थः तरंगापत्रस्थः इति केचन शब्दाः तत्र। अत्रापि अत्रापि उत्तरपदं किमस्ति? अपयदादिषु पञ्चसु अन्यतमं भवेत्, न अन्यत्। किन्तु एषः समासः सर्वत्र न भवति। शिष्टप्रयोगं दृष्ट्वा समासो वक्तव्यः। ज्येष्ठाः यथा कथयन्ति शिष्टानां प्रयोगं दृष्ट्वा समासः करणीयः इति। अतः तत्रापि एवमस्ति, प्रासादात् पतितः प्रासादपतितः इति समासः न भवति। एतत् किञ्चित् कन्फ्यूसिङ्ग् अस्ति, तस्मादेव आचार्यः तत्र कथयति शिष्टप्रयोगं दृष्ट्वा समासः वक्तव्यः इति। ज्येष्ठाः आचार्याः तेषां प्रयोगम् अत्र प्रमाणम्, अन्यत् किमपि नास्ति। पञ्चम्यन्तः शतशब्दः सहस्रशब्दश्च पर इति शब्देन समस्यते। तस्मात् किं भवति? शतात् परे इति परशताः, सहस्रात् परे इति परसहस्राः इति तत्र उदाहरणानि सन्ति। केचन तत्र एवमस्ति, तत्र पूर्वं परशब्दः उत्तरपदमस्ति, तर्हि पूर्वनिपातः तत्र नियमितः अस्ति। सहस्रात् परे इत्यत्र परशब्दः अस्ति, सः अपि पूर्वम् आगच्छति इति तत्र पूर्वनिपातः शास्त्रे निर्दिष्टः अस्ति। पूर्वनिपातः अरे बहु कोलाहलः, म्यूट् कुर्वन्तु। एवं तत्र नियमः अस्ति। एवं शतात् परे शतपरे एवं एतावत् पर्यन्तं पञ्चमी तत्पुरुषः। एतावत् इदानीं वयम् अत्र तिष्ठामः। पञ्चमी तत्पुरुषपर्यन्तं षष्ठी तत्पुरुषः, अनन्तरं ततोपि उत्तरविवरणं वयम् अग्रिमे सप्ताहे वयं पश्यामः। इदानीं वयम् अत्र तिष्ठामः, किञ्चित् शान्तिमन्त्रेण वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। हरि ओम। गुरुभ्यो नमः। सर्वेषां शुभरात्रिः। धन्यवादः।